ఓం శ్రీ దుర్గాదేవి నమః, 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 ఓం శ్రీ దుర్గాదేవి నమః। एकुन्देदुसारधवलाया शुभस्मिताया वीणावरदनिकराया श्वेतपद्माष्टाया ब्रह्मचुशङ्करी श्यामां पातु सरस्वती भगवती निषेधन। ओम श्री परमात्मे, ओम श्री परमात्मे। जय हिंद, जय भारत। आप सबका स्वागत है। मैं राम ऋषि आपसे निवेदन करता हूँ, चैनल को सब्सक्राइब करें, लाइक करें, शेयर करें। सत्य के साथ, सनातन के साथ, धर्म के साथ, विचार के साथ, बुद्धि के साथ, विश्वास के साथ, परंपरा के साथ, विरासत के साथ, अपनों के साथ, राष्ट्र के साथ, दुनिया के साथ, समुद्र के साथ, जल के साथ, वायु के साथ, अग्नि के साथ, आसमान के साथ, सूर्य के साथ, चंद्रमा के साथ, पर्यावरण के साथ, मानवता के साथ, जीवन के साथ, मृत्यु के साथ, आत्मा के साथ, संस्कृति के साथ, सभ्यता के साथ, संस्कार के साथ हम लोग खड़े थे, खड़े हैं और खड़े रहेंगे। हम रहें या ना रहें, राष्ट्र रहनी चाहिए। हम रहें या ना रहें, सत्य रहनी चाहिए। हम रहें या ना रहें, सनातन रहनी चाहिए। हम रहें या ना रहें, धर्म रहनी चाहिए। धर्म एक था, एक है और एक ही रहेगा। धर्म कभी दूसरा हो ही नहीं सकता है। जो इस पृथ्वी पे सत्य है वही सनातन है, जो सनातन है वही धर्म है। शुरू करते आज हम लोग अर्थ तंत्रोक्त रात्रि सूक्तम। अर्थ तंत्रोक्त रात्रि सूक्तम सिर्फ संस्कृत भाषा में है, इसकी हिंदी अनुवाद नहीं दी गई है। सिर्फ संस्कृत में इसका हम लोग पाठ के रूप में करते हैं। ओम विश्वेश्वरी जगद्धात्री स्थित संहार कारणिं नन्द्रा भगवती विष्णोर्तुलां तेजसः प्रभु। ब्रह्मोवाच त्वं स्वाहा त्वं स्वाधा त्वं हि वष्टकार स्वरात्मिका सुधा त्वं क्षरे नित्ये त्रिधा मात्रम्बिका स्थिता अर्धमात्रा स्थिता नित्या यानुर्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयेत ध्यार्यते विश्वं त्वयेत सृज्यते जगत् त्वयेत पाल्यते देवी त्वं तस्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा सहितिरूपां ते जगतो अस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भगवती महादेवी महाशुरी प्रकृतिसत्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर् महारात्रिर् मोहरात्रिश्च दारुण त्वं श्रीसत्त्वमीश्वरी त्वं ऋत्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टि सत्त्वं शान्तिः शान्तिरेव च खण्डगिनी शूलिनी घोरा गर्दिनी चक्रिणी तथा शाङ्किनी चापिनी वानभुसुण्डी परिधा युधा सौम्या सम्यतरोतरा सीसा सौम्यी भय सत्वती सुंदरी परापराणां परमा त्वमेव परमेश्वरी। यच्च किंचित् क्वचित्तस्तु सदसद्याखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं हस्तयते अस्तूयसि तदा यया त्वया जगत्स्रष्टा जगत्पाति यो जगत् सोऽपि निन्द्रावशं नीतः कस्सत्त्वा अस्तोतिमीश्वरः। विष्णु शरीर ग्रहण महनीशान एव च कारितास्ति योति अतस्त्वां कः अस्तु तुम शक्तिमान भवेत्। सा त्वामिर्थ्यं प्रभावी श्वेरुद्रारे देवी स्तुता मोहयेतो दुरार्धवासुरो मधुकेटभो प्रभो प्रबोध च जगत्स्वामी नियतामुच्यते लघु बोधस्य क्रियतामस्य हन्तु मेतो महासुर इति रात्रिसुक्तम। इस प्रकार से हम लोग का ये पूर्ण हुआ। आप सबको सत्सत नमन। जय श्री हरि, जय श्री हरि, जय श्री हरि। जा पर कृपा राम की हुई, ता पर कृपा करे सब कोई। राम की कृपा के बिना मनुष्य मात्र का कृपा जीव के ऊपर नहीं हो सकता है। जय माँ, जय माता जी, जय माता जी, जय हो श्री।